दृष्टवन्तः खलु स्फूर्तिदायिन्याः उत्साहवर्धिन्याः मञ्जुलभाषिन्याः भाषणं श्रुत्वा सर्वेषां मनसि अपि संस्कृतपठने आसक्तिः आगतः किल? आगतः वा? उत्तमम्। आं भगिनी, अस्माकं बालकेन्द्रे अस्मिन् वर्षे शताधिकछात्राः श्रद्धया संस्कृतं पठन्ति। किन्तु ते सर्वे किमर्थं पठन्ति भवती जानाति वा? सरलभाषा संस्कृतं, सरसभाषा संस्कृतं, सरलसरसमनोज्ञमञ्जुलदेवभाषा संस्कृतम्। आं, देवभाषा संस्कृतं। देवभाषा संस्कृतं सर्वासां भाषाणां मूलम् अस्ति। तत्तु जानामि, किन्तु भवती वदति चेत् अहं कथं विश्वसामि? मां न विश्वसति चेत् शिशिरवर्गस्य पठामि संस्कृतं नित्यम् इति रूपकं पश्यतु। अस्तु, पश्यामः। अहं संस्कृतकक्षां गच्छामि। भवान् न आगच्छति? संस्कृतं बहु अस्ति भो, किमर्थं पठनीयं? संस्कृतभाषा सर्वासु भाषासु मधुरा अस्ति। संस्कृतभाषा तु बहु भाषाणाम् आधारः अस्ति। आम्, न केवलं भारतीयभाषा, आङ्ग्ल, ग्रीक्, लाटिन्, स्पानिश् भाषाः अपि संस्कृतपदानाम् उपयोगं कुर्वन्ति। किं भो, भवती असत्यं वदति इति चिन्तयामि। असत्यं ब्रो इति पदं यत् भवान् उक्तवान् तस्य पदस्य मूलं भ्रातृ इति अस्ति। तथैव मातृ, मदर्, पितृ, फादर्, दुहितृ, डाटर्, एतानि सर्वाणि पदानि संस्कृते नैव आगतानि। एवं वा? यत् रोचते तत् किमपि न वदतु। अस्तु अस्तु, इदानीं मह्यं पिपासा अस्ति। अहं कास्को गत्वा आरेञ्ज् फलरसम् आनयामि। आरेञ्ज् एतत् पदमपि संस्कृतादेव आगतं। संस्कृते वयं नारङ्गः इति वदामः। आम् आम्, अहं श्रुतवती। स्पानिश् भाषायाम् अपि नारङ्ग इत्युक्ते आरेञ्ज् इति एव। न ब्रो, अहं विश्वासं न करोमि। पुनः पुनः भवान् संस्कृतपदानि उपयोगं करोति, किन्तु संस्कृतमिति न जानाति। न इति पदं यत् भवान् उक्तवान्, न इति पदम् अपि संस्कृतमेव। ओहो, तर्हि संस्कृतं बहु विस्तृतम् अस्ति वा? आम्, संस्कृतभाषा तु बहु पुरातनं, बहु भाषामूलं च अस्ति। अतः भवान् अपि संस्कृतकक्षाम् आगच्छतु। अस्तु, आगच्छामि। मिलित्वा गच्छामः। भोः, आगच्छतु, संस्कृतकक्षां गच्छामः। न गच्छामि, अहं वीडियो गेम् क्रीडामि। वीडियो गेम्? तस्य नाम किम्? अवतार् फ्रॉम् टिम्बर् पेण्डोरा इति तस्य नाम। भवान् जानाति वा, अवतारः इति पदं संस्कृतात् एव आगतम्। आम्, सत्यं। यथा रामः, कृष्णः च विष्णोः दशावतारेषु सन्ति, तथा एव। वीडियो गेम्स् क्रीडायां भवान् अनेकान् अवतारान् उपयुज्य क्रीडति खलु? एवमेव। अपि च नेम् इति आङ्ग्लपदस्य व्युत्पत्तिः संस्कृतस्य नाम इति पदात् अस्ति। अहम् एतत् सर्वं न जाने। संस्कृतभाषा उत्तमा भाषा।
भाषा अस्ति। आगच्छन्तु सर्वे कक्षां गच्छामः। सर्वे आगच्छन्तु। सर्वे उपविशन्तु। नमः सर्वेभ्यः। नमस्ते। योगः कर्मसु कौशलम् इति संस्कृतोक्तिः अस्ति। सर्वे जानन्ति खलु? आगच्छन्तु अद्य तद्विषयं पठामः। माधव वदतु। आं पण्डितवर्ये, योग इति पदम् आङ्ग्लभाषायाम् अपि अस्ति। आं सत्यं, संस्कृतेन एव तत् पदम् आगतम्। अक्षज वदतु। कर्म इति पदमपि आङ्ग्लभाषायाम् अस्ति। पण्डित इति पदमपि अस्ति। भवन्तः सर्वे सम्भाषणे बहूनि आङ्ग्लपदानि उपयोगं कुर्वन्ति। तेषु अनेकानि संस्कृतमूलपदानि एव। सौरभ वदतु। संस्कृतभाषायाः मूलं किम्? अहं जानामि। संस्कृतभाषायाः मूलं माहेश्वरसूत्राणि। उत्तमछात्राः। संस्कृतभाषा शिवस्य ढक्कानादेन आगता। सर्वे उत्तिष्ठन्तु, शृण्वन्तु। नृत्तावसाने नटराजराजो ननाद ढक्कान् नवपञ्चवारम् उद्धर्त